श्री कामासिकाष्टकम् श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणं कामादिदिवसञ्जीयात् कश्चिदद्भुतकेसरी तपनेन्द्वग्निनयनस्तापानपचिनोतु नः तापनीयरहस्यानां सारः कामासिका हरिः आखण्डमादिपुरुषं कण्ठीरवमुपरि कुण्ठितारातिं वेगोपकण्ठसङ्गात् विमुक्तवैकुण्ठबहुमतिमुपासे बन्धुमखिलस्य जन्तोः बन्धुरपर्यङ्कबन्धरमणीयं विषमविलोचनमीडे वेगवतीपुलिनखेलिनरसिंहं स्वस्थानेषु मरुद्गणान् नियमयन् स्वाधीन सर्वेन्द्रियः पर्यङ्कस्थिरधारणाप्रकटितप्रत्यन्मुखावस्थितिः प्रायेण प्रणिपेदुषः प्रभुरसौ योगं निजं शिक्षयन् कामानातनुता दशेष जगतां कामासिका केसरी विखस्वरनखस्वरुक्षतैरण्यवक्षस्थली निरर्गलविनिर्गलधृतिरसिन्धुसन्ध्यायिताः अवन्तु मतनासिका मनुच पञ्चवक्त्रस्य माम् अहं प्रथमिकामितः प्रकटिता वा बाहवः सटापटलभीषणे सरबसाट्टासोद्भटे स्फुरत्कृतिपरिस्फुटद्भ्रुकुटिकेऽपि वक्त्रे कृते कृपाकपटके सरेन्दणुजडिम्बदत्तस्थना सरोजसदृशा दृशा व्यतिविषज्यते व्यज्यते त्वयि रक्षति रक्षकैः किमन्यैः त्वयि चारक्षति रक्षकैः किमन्यैः इति निश्चितद्धि श्रयामि नित्यं नृहरे वेगवती तटाश्रयं त्वाम् इत्थं स्तुतः सकृतिहाष्टभिरेशपद्यैः श्रीवेङ्कटेशरचितैस्तृतशेन्द्रवन्द्यः दुर्दान्तघोरदुरितद्विरदेन्द्रभेदी कामासिकान्नरहरिर्वितनोतु कामान् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।